सत्कृत्यान् युगादीपान् गोपालय नमः गोपतेन ग्रामान् गोचर्मसनान् हिरण्यभावेन प्रवेशिन्ना गृहपालान् प्रकुष्ठारय नमः महर्षान् जीतकामान् हितेन्द्रान् गान्धारान् सुवासान् तपसक्तान् रतये नमः मागीतान् मानित्यान् अप्सुरगण सेवितान् मागीतमिन मादातमिनेकसानूचरान् चलान् मावेदनीयान् आदेशान् सर्वगन्ध सुखावान् तोरणान् धारणान् वातान् परिधीनं पतिकेचरान् संयोगवर्धनान् उद्धान् तिरुद्धान् पुनादीकान् नित्यायान् देवासुरपते नमः पते नमः युक्तान् युक्तभाविनं देवागिरि सुपर्वणान् आषाढान् सुषाढान् ध्रुवान् आवर्तमन भूषणं वसुरेतान् महावतान् विमर्शान् शिरोहारिणं सर्वलक्षणलक्षिताम् अक्षार्योगिनं सर्वयोगिनं समां न्यायान् असमां न्यायान् तीर्थदेवान् मारतान् निर्जीवान् जीवनान् मन्त्रान् शुभाक्षान् बहुकर्कशान् रत्नप्रभुतान् रत्नांगान् मार्णमणिपान् विधिर्म मूलान् विशालान् व्यक्तान् तपोनिधिर्म मारोनान् मदिरोनान् शीलधारिणं मायशचिनं सेनाकल्पान् महाकल्पान् योगान् युगकरान् युगरूपान् मानागहनान् अवधानुन्यानिरूपणान् पादान् पण्डितान् अचलोपमान् बहुमालान् महामालान् शशिनिहरसुलोचनान् विस्ताराय लवनाकृपान् त्रियुगान् सफलोदयान् त्रिलोचनान् विच्छन्नागान् मणिविन्दान् विसर्गान् सुमुखान् शरान् सर्वायुधान् सहायन निवेदनान् सुखाजातान् सुगन्धरान् महावरुन् ओम सुखाजातान् सुगन्धरान् महाधनुषिनं भगवते गन्धपालिनीनं सर्वकर्मणामित्यानां मन्तानाय बहुलाय वायुविनं सकलान् सर्वलोचनान् तलस्थालान् करस्थालिनीनं ऊर्ध्वसहनान् महदीनं छत्रान् सुछत्रान् विख्यातलोकान् सर्वस्याग्र